कालिकनिवाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतशोधरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि शरोर्वाक्षि तद्वन्दनानि दुरिताहरतोद्यतानि मामेव मातर्निशं कलयन्तु मामे यत्कटाक्षसमुपासनाविधे सेवकस्य सकलार्षसम्पदा सन्तनोति वचनान्यमानसै स्वां मुरारिहृदयेश्वरीं भजे सरसिजलये सरोजहस्ते धवलतमांशुगन्धमालशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं दिग्धस्तिभिकनककुम्भमुखा प्रशस्त स्वरवाहिनीं विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषां लोकादिनाथगृहिणीं मृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्णतरङ्गितैरिताङ्गे अवलोकये मां किञ्चनानां प्रथमं पात्रं कृत्तिं दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिरन्वहं त्रयीमयी ध्रुवनमातरं रमामः गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भवदेवदाशयाय श्रीमच्छङ्कराचार्यविरचितं कनकधारास्तोत्रं